गुणत्रयातीतः त्वं वस्तात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इंद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चंद्रमास्त्वं ब्रह्म भूर्भुवस्वरं गणादिं पुरुच्चार्य वर्णादिं तदनन्तरं अनुस्वार परतरः हर्षदूतं सितं तारेण रुद्धं एतत्तव मनुस्वरूपं गकार पूर्वरूपं अकारो मध्यमरूपं अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसंकारं सहितासन्धिः सहिषा गणेश विद्या गणकरुषे निचत्रकायति छन्दः गणपतिर्देवता ओम गं गणपतये नमः अमेकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्ते विभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवासस्सं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं